चिक्लेत इव विश्रुतः ऋषयस्ते त्रयपुत्रा स्वयं श्रीदेवी देवता पद्मासने पद्मपूरो पद्माक्षी पद्मसंभवे त्वं मां भजस्व पद्माक्षी येन सौख्यं लभाम्यहम् अश्वदायी च गोधायी धनधायी च महाधने धनं मेक्षतां देवीं सर्वकामार्थसिद्धये पुत्रपौत्रो धनं धान्यं हस्तस्वाजा विगोरथं प्रजानां भवसि माता आयुष्मन्तं करोतु मां चन्द्राभां लक्ष्मीं ईशानां सूर्याभां श्रियमीश्वरीं चन्द्रसूर्याग्निसर्वाभां श्रीमहालक्ष्मीमुपास्महे धनमग्निर्धनं वायुर्धनं सूर्योर्धनं वसुः धनमिन्द्रो बृहस्पतिर्वरुणः धनमस्तु ते वैनतेय सोमं पिबतोरुद्रः सोमं धनस्य सोमिनो मह्यं ददातु सोमिनीं न क्रोधो न च मात्सर्यं न लोभो नाशुभामतिः भवन्ति कृतपुण्यानां भक्तानां श्रीसूक्तं जपेत् सदा वर्षन्तु ते विभावरे दिवो अप्रश्य विद्युतः रोहन्तु सर्वबीजान्यव ब्रह्मद्विषो ओजहि पद्म